श्रीगायत्री रामायणं पुराणोक्तं निरतं। तपस्वी वाग्विदाम्बरं नारदं परिपप्रजा वाल्मीकिर्मुनिपुङ्गवं सहत्वा हत्वा राक्षसान् सर्वान् यज्ञानघुनन्दन ऋषिभिः पूजितः सम्यक् यदेन्द्रो विजयी पुरां विश्वामित्र स धर्मात्मा श्रुत्वा जनकभाषितं वत्सरामा धनु पश्य इति राघवमब्रवीत् तुष्टावास्या तदा वंश्यं प्रविश्य सा विशाम्पते शयनीयं नरेन्द्रस्य तदा साज्यव्यतिष्ठता वनवासं हि संख्याया वासांस्याभरणानि च बत्तारमनुगच्छन्त्यै सीतायै श्व्यशुरो ददौ राजा सत्यं च धर्मश्च राजा कुलवतां कुलं। राजा माता पिता चैव राजा हितकरो नृनां निरीक्ष्य सा मुहूर्तं तु ददस्य भरतो गुरुं बुटजे राममासीनम् जटावल्कलदारिणं यदि बुद्धिः कृता मगस्यं तं महामुनिम् अद्यैव गमने बुद्धिं रोचयस्व महायस भरतस्मार्यपुत्रस्य श्वश्रूणां मम च प्रभो मृगरूपमिदं व्यक्तम् विस्मयं जनयिष्यति गच्छ श्रीग्रमितो रामसुग्रीवं तं महाबलं वयस्यं त्वं कुरुष् क्षिप्रमितो गत्वा जरागवा देशकालौ प्रतीक्षस्व रममानः प्रिया प्रिये सुखदुःखसहकाले सुग्रीवसगोपवां व्यास्ते तु तपःसिद्धा तपसा वीतकल्मषा प्रष्टव्याश्चापि सीताया प्रवृत्तिं विनयान्वितै सा निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् मारुतात्मजा धन्या देवास्सगन्धर्वा सिद्ध्याश्च परमशय मम पश्यन्ति ये नादं रामं राजीवलोचनं मङ्गलाभिमुखी तस्य सा तदासीन्महकपे भूपतस्ते विशालाक्षी प्रयता हव्यवाहनम् हितं महादं मृदुपूर्वसंहितं व्यतीतकालायती संप्रतिक्षमं निशम्य मुपस्थितज्वर प्रसंगवा मत्तरमेदत ब्रवीत् धर्मात्मा रक्षसां श्रेष्ठस्सम्प्राप्तोऽयं विभीषण लङ्कैश्वर्यं ध्रुवं श्रीमानयं प्राप्नोच्च कण्टकम् यो वज्रपाता शनिसन्निपातान्न चुक्षुभेनापि चचाल राजा स रामबाणाभिहतो बृषात्तश्चचाल च पञ्चमुमोच वीर यस्य विक्रममासाज्य राक्षसा गता मन्ये राघवं वीरं नारायणमनामयं ज्ञाते ददृशरे रामं दहन्तमरिवाहिनीं मोहितः परमास्त्रेण गान्धर्व्येण महात्मना प्रणम्य देवताभ्यश्च ब्राह्मणेभ्यश्च मैथिली बद्धाञ्जलिपुटा चेदमुवाचग्निसमीपता चलनात् पर्वतेन्द्रस्य गणादेवाश्च कम्पिता चचालपार्वती चापि तदा श्लिष्टा महेश्वरं दाराः पुत्राः पुरं राष्ट्रं भोगाच्चादनभाजनं सर्वमेवा विभक्तम् भविष्यति हरीश्वर यामेव रात्रिं शत्रुघ्न पर्णशालां समानिशत् तामेव रात्रिं सीतापि प्रसूतादारकद्वयम् इदं रामायणं कृत्नं गायत्रीबीजसंयुतं त्रिसंयं यः पटेन्नित्यम् सर्वपापैः प्रमुच्यते गायत्री रामायणं सम्पूर्णम् मङ्गलं कोसलेन्द्राय महनीयगुणात्मने चक्रवर्तितनूजाय सर्वभौमाय मङ्गलं मङ्गलं मङ्गलम्